श्रीनृसिंहप्रार्थना। ध्यायामि नारसिंहाख्यं ब्रह्मवेदान्तगोचरं भवाब्धि तरुणोपायं शङ्खचक्रधरं परं नीलां रमाञ्च परिभूय कृपारसेन स्तम्भे स्वशक्तिमनगां विनिधाय देवा प्रह्लादरक्षणविदायं वती कृपाते श्रीनारसिंह परिपालय मां च भक्तं श्रीनृसिंह द्वादशनामस्तोत्रं। हरिः ओम्। अस्य श्रीनृसिंह द्वादशनामस्तोत्रमहामन्त्रस्य वेदव्यासो भगवान् ऋषि अनुष्टुप् छन्द लक्ष्मीनृसिंहा देवता श्रीनृसिंहप्रीत्यर्थे जपे विनियोग। प्रथमं तु महाज्वालो द्वितीयं तूग्रकेसरी तृतीयं वज्रदंष्ट्रश्च चतुर्थं तु विशारद पञ्चमं नारसिंहश्च षष्ठः कश्यपमर्दन सप्तमो यातु हन्ता चाष्टमो देववल्लभ नवमं प्रह्लादवरदो दशमो अनन्तहस्तक एकादशो महारुद्रो द्वादशो दारुणस्तदा द्वादशैतानि नामानि नृसिंहस्य महात्मना। श्रीलक्ष्मीनृसिंहस्तोत्रं। कुन्देन्दुशङ्खवर्ण कृतयुग भगवान् पद्मपुष्पप्रभासा त्रेतायां काञ्चनाभ पुनरपि समये द्वापरे रक्तवर्ण शङ्को सम्प्राप्तकाले कलियुगसमये नीलमेघश्च नाभौ प्रज्योतसृष्टिकर्ता परबलमदन पातु मां నారసింహ। లక్ష్మీ నృసింహ ధ్యానము. ఆపదలు నివారణకు ఈ ధ్యానము చాలా అత్యంత ప్రీతికరమైనది. ఉగ్రం వీరం మహావిష్ణుజ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుం నమామ్యహం. ఉగ్రం వీరం మహావిష్ణు జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుం నమామ్యహం. ఉగ్రం వీరం మహావిష్ణు జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుం నమామ్యహం. ఉగ్రం వీరం మహావిష్ణు జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుం నమామ్యహం. ఉగ్రం వీరం మహావిష్ణు జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుం నమామ్యహం. ఉగ్రం వీరం మహావిష్ణు జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుం నమామ్యహం. ఉగ్రం వీరం మహావిష్ణు జ్వలంతం సర్వతోముఖం నృసింహం భీషణం భద్రం మృత్యుం నమామ్యహం. ఉగ్రం వీరం మహావిష్ణు జ్వలంతం సర్వతోముఖం. नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णु ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णु ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्। उग्रं वीरं महाविष्णु ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यहम्।